नमस्ते मित्राणि। अद्य वयं शृङ्गगिरौ विद्यमानं शङ्करगिरिमागताः स्मः। गमनमार्गम् एवमस्ति, द्रष्टुं शक्नुमः। अत्र बहु व्यवस्थितरूपेण कृतमस्ति। अत्र अत्रैव पादरक्षान् त्यक्त्वा उपरि गन्तव्यम्। रात्रौ एवं दृश्यते। अत्र चालू है वीडियो। इतः यदि पश्यामः तत्र मठस्य गोपुरमपि दृश्यते। येषां कृते न शक्यते तेषां कृते लिफ्ट् व्यवस्था अपि अत्र कृता अस्ति। अत्र इदं व्यू पॉइंट अस्ति। यदि अत्र दिवाकाले आगच्छामः तर्हि इतः छायाचित्रं स्वीकर्तुं बहु समीचीनं स्थलम् अस्ति। अत्र गमनागमने तु क्लेशः नास्ति एव, क्वचिदपि क्लेशः न अनुभूयते। मित्राणि यदि अत्र आगच्छन्ति तर्हि गमनात् पूर्वम् अत्र एकदा भुक्त्वा एव गच्छन्तु। पश्यन्तु के आगताः इति। अयं गौरवः, अयं फोटोग्राफर् अस्माकं छायाचित्रकः, अयम् अभिकः। पश्यन्तु अत्र अयं छायाग्राहकः अस्य छायाग्रहणं कुर्वन् अस्ति। अस्तु मित्राणि, पुनः अग्रिम व्लॉग मध्ये मिलामः। राम राम।